मामासवाय नमः, वसुन्धराय नमः, विष्णुवे नमः, मधुसूदनाय नमः, त्रिविक्राय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, पद्मनाभाय नमः, अनुरुद्धाय नमः, पुरुषोत्तमाय नमः, दोषाय नमः, नरसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, कन्यादान परमहं करिष्ये अदानन्दवीर्यस्य श्रीमदादिनारायणस्य। ॐ अदानन्दवीर्यस्य श्रीमदादिनारायणस्य चिन्तया परिविकासिकेभ्यः महाजलौकमध्ये परिब्रह्माणामनेककोटिब्रह्माण्डगण्डगमे ज्योतिर्पतिशिरे तस्य अतल वितल सुतल तलातल रस्तल महातल पातालनागलोकस्य सप्तपातालनागलोकस्य भुवलोक सुवर्लोक महालोक जनलोकादि लोकस्य महाराजमण्डल मण्डयते न प्रेम पौत्रें पुत्रे नाम्नीं कन्याय ब्रह्मपुत्राय लक्ष्मी श्री सीतारामचंद्राय वराय लक्ष्मी नाम्नी कन्याय सीता महादेवी कन्याय उपाभ्यां बालाभ्यां नमो अनंताय। చదువుకుండు అదానందవీర్యశ్రీవరాజనారాయణస్య మహాజలోకमध्ये హరిబ్రహ్మాణమనేకకోటిబ్రహ్మాండగండగమే గోభిపతిశ్రీ తస్య అతల వితల సుతల తలాతల రస్తల మహాతల పాతాళనాగలోకస్య సప్తపాతాళనాగలోకస్య భువలోక సువర్లోక మహాలోక జనలోకాదిలోకస్య మహారాజమండల